नमो नमः। यस्य यस्य हि कार्यस्य फलितस्य विशेषतः क्षिप्रम क्रियमाणस्य कालः पिबति तद्रसम्। शीघ्रकृत्येषु कार्येषु विलम्बयति यो नरः तत्कृत्यं देवतास्तस्य कोपाद विघ्नन्त्य संशयम्। मंत्रीरूपा हि रीपवः संभाव्यन्ते विचक्षणैः ये हि तं वाक्यमुत्सृज्य विपरीतोपसेविनः। अस्ति यद्यपि सर्वत्र नीरं नीरजमण्डितं रमते नमरालस्य मानसं मानसं विना। खद्योतो द्योतते तावत् यावन्नोदयते शशी उदीते तु सहस्रांशौ न खद्योतो न चन्द्रमाः। तावत् भयाति भेतव्यं यावत् भयमनागतम् आगतं तु भयं वीक्ष्य नरः कुर्याद्यथोचितं। यत्र विद्वजनो नास्ति श्लाघ्यस्रतालपधिरपि निरस्तपादपे देशे एरण्डोऽपि द्रुमायते। सर्वनाशे समुत्पन्ने अर्धं त्यजति पण्डितः अर्धेन कुरुते कार्य सर्वनाशो हि दुत्सहः। वाङ्माधुर्या नान्यदस्ति प्रियत्वं वाक्यारुष्या चापकारोऽपि नान्यः। किं तद्द्रव्यं कोकिलेनोपनीतं को वा लोके गर्दभस्यापराधः। प्रथमवयसि पीतं तोयमल्पं स्मरन्त शिरसि निहितभारा नारिकेलानराणां। सलिलममृतकल्पं दद्युरा जीवितान्तं नहि कृतमुपकारं साधवो विस्मरन्ति। बन्धनानि किल सन्ति बहूनि प्रेमरज्जुमयबन्धनमाहुः। दारुभेदनिपुणोऽपि षडङ्ग्रिर्निष्क्रियो भवति पङ्कजकोशे। धनानि भूमौ पशवश्च गोष्ठे भार्या गृहद्वारि जन श्मशाने। देहस्थितायां परलोकमार्गे कर्मानुगो गच्छति जीव एकः। प्राप्तव्यमर्थं लभते मनुष्यो देहोऽपि तं लङ्घयितुं न शक्तः। तस्मान् शोचामि न विस्मयो मे यदस्मदीयं न हि तत्परेषां। सीदन्ति सन्तो विलसन्ति सन्तः पुत्रा म्रियन्ते जनकश्चिरायुः। परेषु मैत्री स्वजनेषु वैरं पश्यन्तु लोका कलिकौतुकानि। गाङ्गमम्बुसितमम्बुयामुनं कज्जलाभमुभयत्र मज्जतः। राजहंस तमसैव शुभ्रता चीयते न चन चाप चीयते। धन्यवाद।